तत्र तं बुद्धिसंयोगल् लभते पौर्वदेहिकं यतते च ततो भूयस् संसिद्धौ कुरुनन्दन तत्र तं तत्र तम् अनुस्वारद उच्चारणे मरिति कारणमुन्दे बुद्धि ब बन्धकारण तत्र तं बुद्धिसंयोगल् अनुस्वारद उच्चारणे नासिकाल रीति संयोगल लभते पौर्वदेहिकं लभते इ भ महाप्राण रस्व बर लभते पौर्व पौर्व देहिकम् यतते चततो भूयस् यतते चततो चरस्व। ಚತತೋ ಭೂಯಸ್ ಭೂ ಮಹಾಪ್ರಾಣ ದೀರ್ಘ ನಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ ಸೌ ರೀತಿ ಭೂಯಸ್ ಸಂಸಿದ್ಧ ಸಂಸಿದ್ಧ ಇಲ್ಲಿ ಸೌ ಅನುಸ್ವಾರದ ಉಚ್ಚಾರಣೆ ನಾಸಿಕಾವೋ ರೀತಿ ಬರಬೇಕು ಸಂಸ್ಧೌ ಕುನಂದನ ನೋಡೋಣ ಪೂರ್ತಿ ಶ್ಲೋಕ ಮತ್ತೊಮ್ಮೆ तत्र तं बुद्धिसंयोगल् लभते पौर्वदेहिकं यतते च ततो भूयस् संसिद्धौ कुरुनन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः ಜಿಜ್ಞಾಸುರಿ ಯೋಗಸ್ಯ ಶಬ್ದಬ್ರಹ್ಮತಿವರ್ತತೆ ಪೂರ್ವಾಭ್ಯಾಸೇನ ಪೂರ್ವಾ ದೀರ್ಘ ಪು ನಂತರ ಅರ್ಧರಕಾರ ವತ್ತೆ ದೀರ್ಘ ಬಂದು ಸೌಮ್ಯಾಘಾತ ಭ್ಯಾಸೇನ ನಲ್ಲಿ ಯಾ ಮತ್ತೆ ಸೇ ಮತ್ತೆ ದೀರ್ಘ ಪೂರ್ವಾಭ್ಯಾಸೇನತೆ ರಸ್ವದೀರ್ಘಗಳ ರಸ್ವ ದೀರ್ಘಗಳ ಮೇಲೆ ಗಮನ ಕೊಡಬೇಕು ಈ ಚರಣದಲ್ಲಿ ಪೂರ್ವಾಭ್ಯಾಸೇನತೆ ತೇನೈವ ರಿಯತೆ ಇಲ್ಲಿ ಅರ್ಧ ಮತ್ತೆ ರಿ ರಸ್ವರಿ ಇವೆರಡರಿಂದ ಕೂಡಿದ ಸಂಯುಕ್ತ ಅಕ್ಷರ ಇದೆ ರಿಯತೆ ಹ್ಯವಶೋಪಿಸ पि अर्धः पूर्तिय इहवशोऽपि सः जिज्ञासुरपि जिमेले आघात सुरपि मूरुसः ह्रस्व जिज्ञासुरपि योगस्य गमेले आघात योगस्य शब्दब्रह्मातिवर्तते शब्द ब्रह्मा आघात मेले गमन कर्तु शब्द ब्रह्माति वर्तते नोडोण पूर्ति श्लोक पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिबिषः अनेकजन्मसंसिद्ध याति पराङ्गतिम् नद्यतमानस्तु प्रयत् अर्ध नाद नद अर्ध दकारा, दकारा यतमानस्तु जोड़ी से मेरे दगा प्रयत्नाद्यतमानस्तु योगी सौ शुद्ध के विशहं सौ अनुस्वारणे दा उच्चारणे मूगिन म ए रीति संशुद्ध शू मेले आघात किल्बिषः की मेले आघात कोने श योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस् अनेक जन्म संसिद्धस्सर्ग रीति ततो याति पराङ्गतिम् नोडोणा पूर्तिश्लोक प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल् वृषः ततो याति पराङ्गतिम् तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु